अथ श्री धन्वन्तरी स्तोत्रम्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम् अच्युतानन्द गोविन्द विष्णु नारायणामृता रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिं। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम् अच्युतानन्द गोविन्द विष्णु नारायणामृता रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिं। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ
वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिम्। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिम्। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय
विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृता रोगान् मे नाशयाशेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिं। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्मस्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृता रोगान् मे नाशयाशेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिं। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ
नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलोकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्म स्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यम् वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिम्। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय वज्रजलोकहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे स्वाहा। ॐ वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्म स्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यम् वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिम्। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये
अनारोग्यम न तेषां स्यात् सुखम जीवन्ति ते चिरम्। ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय वज्रजलोक हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा। ओम वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ओम शंखं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्म स्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलांगं कटितविलसत् चारुपीताम्बराढ्यम् वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिम्। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय वज्रजलोक हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा। ओम वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ओम शंखं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्म स्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलांगं कटितविलसत् चारुपीताम्बराढ्यम् वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे
धनवन्तरिं हरिम् धनवन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय वज्रजलोक हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा। ओम वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्म स्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे। आरोग्यं दीर्घमायुष्यं बलं तेजो धियं श्रियं स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धन्वन्तरिं हरिम्। धन्वन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय वज्रजलोक हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा। ओम वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्। ॐ शङ्खं चक्रं जलौकां दधदमृदघटं चारुदोर्भिश्चतुर्भिः सूक्ष्म स्वच्छातिहृद्यां सुखपरिविलसन् मौलिमं भोजनेत्रम् कालां भोदोज्ज्वलाङ्गं कटितविलसत् चारुपीताम्बराढ्यं वन्दे धन्वन्तरिं तं निखिलगदवन प्रौढदावाग्निलीलम्। अच्युतानन्द गोविन्द विष्णु नारायणामृत रोगान् मे नाशया शेषान् आसु धन्वन्तरे हरे।
आरोग्यम दीर्घमायुष्यम बलम तेजो धियम श्रियम स्वभक्तेभ्यो नुगृह्णन्तं वन्दे धनवन्तरिं हरिम्। धनवन्तरेरिकं श्लोकं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम्। ओम नमो भगवते वासुदेवाय धन्वन्तरये अमृत कलश हस्ताय वज्रजलोक हस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्री महाविष्णवे स्वाहा। ओम वासुदेवाय विद्महे सुधाहस्ताय धीमहि तन्नो धन्वन्तरिः प्रचोदयात्।